प्रधानमंत्री नरेंद्र मोदी अद्य दृश्य संवाद तंत्रेण मध्यप्रदेश स्टार्टअप नीतेः शुभारंभं करिष्यति। इन्दौरे आयोजिते एतस्मिन् नवोद्योगारम्भ सम्मेलने श्रीमोदी नवोद्योगी समुदायमपि सम्बोधयिष्यति। केंद्रीय अल्पसंख्यक प्रकरणानां मंत्री मुख्तार अब्बास नकवी उत्तर प्रदेशस्य जलशक्ति मंत्री स्वतंत्र देव सिंहः च रामपुरे देशस्य प्रथमस्य अमृत सरोवर इत्यस्य उद्घाटनं करिष्यतः। अमृत सरोवरः पर्यावरणस्य रक्षायां जलसंरक्षणे च सहायकः भविष्यति। छत्तीसगढ़स्य राजधान्यां रायपुरे विमानपत्तने एका दुर्घटना जाता। उदग्रयानस्य अवतरणकाले अस्यां दुर्घटनायां उभौ अपि उदग्रयानचालकौ मृत्युम् उपगतौ। श्रीलंकादेशे राजनैतिकोहापोह मध्ये रानिल विक्रमसिंहे प्रधानमन्त्रिपदाय शपथं गृहीतवान्। यूनाइटेड नेशनल पार्टी इति नेता विक्रमसिंहे षष्ठवारं प्रधानमन्त्रिपदाय चितः। आईपीएल इति 20-20 क्रिकेट स्पर्धायाम् अद्य रॉयल चैलेंजर्स बेंगलोर दलं पंजाब किंग्स दलं सम्मुखीकरिष्यति। ह्यः मुम्बई इंडियंस दलेन चेन्नई सुपर किंग्स दलं 5 क्रीडकैः पराजितम्। भारतीय पुरुष बैडमिंटन प्रतिस्पर्धायां भारतीय दलं थॉमस कप प्रतियोगितायां प्रथमवारं पदकं विजित्य इतिहासं रचितवत्। भारतीय दलेन ह्यः बैंकॉके आयोजिते प्रागुपान्त्यचक्रे मलेशिया दलं पराजितम्। अभिवादये, अहमस्मि ऋचा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य दृश्य संवाद तंत्रेण मध्यप्रदेश स्टार्टअप नीतेः शुभारंभं करिष्यति। इन्दौरे आयोजिते एतस्मिन् नवोद्योगारम्भ सम्मेलने श्रीमोदी नवोद्योगी समुदायमपि सम्बोधयिष्यति। अपि च मध्यप्रदेश स्टार्टअप पोर्टल इत्येतत् अन्तर्जालस्थात्रमपि उद्घाटयिष्यति, यद्धि प्रदेशे नवोद्योगेभ्यः वातावरण निर्माणं करिष्यति। अत्र सम्मेलने प्रशासनेतर क्षेत्रयोः नीति निर्मातारः, नवाचार प्रवर्तकाः, शिक्षाविदः, निवेशकाः, संरक्षकाः, अन्ये च हितधारकाः सहभागं करिष्यन्ति। सम्मेलनावधौ विभिन्न सत्रेषु नवोद्योगिनः शिक्षा संस्थानानां प्रमुखैः समं संवादं करिष्यन्ति। एतदतिरिच्य नवोद्योगारम्भाय विशेष सत्रे नीति निर्मातारः मार्गदर्शनं करिष्यन्ति। उद्यमेभ्यः धनं प्राप्तुं च भिन्न स्रोतसां विषये बोधयिष्यन्ति। प्रधानमंत्री नरेंद्र मोदी नेपालस्य प्रधानमन्त्रिणः शेर बहादुर देउबा इत्यस्य आमन्त्रणमालक्ष्य अस्मिन् मासे 16 दिनाङ्के बुद्धपूर्णिमायाः अवसरे लुम्बिनी स्थलस्य आधिकारिकयात्रार्थं गमिष्यति। 14,200 प्रधानमन्त्रिणः नरेंद्र मोदिनः नेपालस्य इयं पञ्चमी यात्रा भविष्यति। लुम्बिनी स्थले प्रधानमन्त्री मायादेवी मन्दिरे पूजां करिष्यति। प्रधानमन्त्री नेपाल प्रशासनस्य तत्त्वावधाने लुम्बिनी विकास न्यास द्वारा आयोजितं बुद्ध जयन्ती कार्यक्रममपि सम्बोधयिष्यति। अपि च प्रधानमन्त्री लुम्बिनी मठ क्षेत्रस्य अभ्यन्तरे बौद्ध संस्कृति रिक्थाभ्याम् एकस्य केन्द्रस्य निर्माणाय शिलान्यास समारोहे भागं ग्रहीष्यति। अस्मिन् यात्रावधौ द्वौ प्रधानमन्त्रिणौ द्विपाक्षिकोपवेशनमपि करिष्यतः। प्रधानमन्त्रिणः मोदिनः इयं यात्रा भारतस्य प्रतिवेशी प्रथमं नीतिम् अग्रे वर्धयित्वा नेपालदेशेन सह परम्परागत सम्बन्धान् सुदृढीकरिष्यति। केंद्रीय अल्पसंख्यक प्रकरणानां मंत्री मुख्तार अब्बास नकवी उत्तर प्रदेशस्य जलशक्ति मंत्री स्वतंत्र देव सिंहः च रामपुरे देशस्य प्रथमस्य अमृत सरोवर इत्यस्य उद्घाटनं करिष्यतः। अमृत सरोवरः पर्यावरणस्य रक्षायां जलसंरक्षणे च सहायकः भविष्यति। श्री नकवी ह्यः नवदिल्ल्याम् एकस्मिन् कार्यक्रमे अवदत् यत् एतस्य भव्यस्य अमृत सरोवरस्य निर्माणं प्रधानमन्त्रिणः नरेंद्र मोदिनः प्रेरणया उत्तर प्रदेशस्य मुख्यमन्त्रिणः योगिनः आदित्यनाथस्य मार्गदर्शने च अभवत्।
छत्तीसगढ़स्य राजधान्यां रायपुरे विमानपत्तने एका दुर्घटना जाता। विमानपत्तने एकं राजकीयम् उदग्रयानं दुर्घटनाग्रस्तं जातम्। उदग्रयानस्य अवतरणकाले एषा दुर्घटना घटिता इति सूच्यते। मुख्यमंत्री भूपेश बघेलः ट्वीट सन्देशमाध्यमेन असूचयत् यत् अस्यां दुर्घटनायाम् उभौ अपि उदग्रयानचालकौ कैप्टन पांडा कैप्टन श्रीवास्तवः च मृत्युम् उपगतौ। तेन मृतकपरिवारौ प्रति संवेदना प्रकटिता। प्रधानमंत्री नरेंद्र मोदी ह्यः द्वितीयस्य वैश्विकस्य कोविड शिखर सम्मेलनस्य प्रारम्भिकं सत्रं सम्बोधितवान्। अत्र अवसरे प्रधानमंत्री अवदत् यत् कोविड महामारीं सम्मुखीकर्तुं भारतेन जनकेन्द्रिता रणनीतिः अनुसृता। In India, we adopted a people-centric strategy against the pandemic. We have made the highest ever allocation to our annual healthcare budget. Our vaccination program is the largest in the world. We have fully vaccinated almost 90% of the adult population and more than 50 million children. India manufactures 4 WHO approved vaccines and has the capacity to produce 5 billion doses this year. We supplied over 200 million doses to 98 countries bilaterally and through COVAX. प्रधानमन्त्रिणा विश्व स्वास्थ्य संघटने संशोधनानि अभिलक्ष्य बलं दत्तम्। उक्तं च यत् भविष्यति काले स्वास्थ्य समाह्वानानि सम्मुखीकर्तुम् अखिलमपि जगत् सम्भूय कार्यं कुर्यात्। It is clear that a coordinated global response is required to combat future health emergencies. We must build a resilient global supply chain and enable equitable access to vaccines and medicines. WTO rules, particularly TRIPS, need to be more flexible. WHO must be reformed and strengthened to build a more resilient global health security architecture. We also call for streamlining WHO's approval process for vaccines and therapeutics to keep supply chains stable and predictable. As a responsible member of the global community, India is ready to play a key role in these efforts. देशे राष्ट्रव्यापी सूच्यौषध प्रदानाभियानान्तर्गतं साम्प्रतं यावत् 97,90,90,000 कोरोनारोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि। ह्यः सायं 7 वादनं यावत् 12,00,000 एतानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। प्रधानमंत्री नरेंद्र मोदी ह्यः गुजरातस्य भरूचे उत्कर्ष समारोहं दृश्य संवादतन्त्रेण सम्बोधितवान्। एषः कार्यक्रमः जनपदे राज्य सर्वकारस्य चतस्रीणां प्रमुखयोजनानां पूर्णसफलताम् उपलक्ष्य आयोजितः। एताः योजनाः अपेक्षितेभ्यः यथाकालं वित्तीय सहायतां प्रदास्यन्ति। अत्रावसरे प्रधानमंत्री अवदत् यत् एषः उत्कर्ष समारोहः एतस्य तथ्यस्य प्रमाणमस्ति यत् यदा सर्वकारः सत्यनिष्ठया संकल्पपूर्वकं लाभार्थिने यथा योग्यं साहाय्यम् उपपादयति तदा कियन्तः सार्थक परिणामः प्राप्यन्ते। प्रधानमंत्री अवदत् यत् 100% लाभार्थिभ्यः लाभप्राप्तिः अभवत् इत्युक्ते प्रत्येकं मतं प्रत्येकः समुदायः प्रत्येकः वर्गः च समानरूपेण लाभान्विताः जाताः। एतदस्ति सबका साथ सबका विकास। निर्धन कल्याण योजनायाः लाभेन कः अपि वञ्चितः न स्यात् इत्येषः प्रयासः अस्ति।
श्रीमोदी भरूचे उत्कर्ष समारोहे दृश्य संवाद तंत्र द्वारा एकेन दृष्टिविहीन लाभार्थिना समं संवादकाले भावुकः संवृतः। गंभीरार्थिक संकटापन्ने श्रीलंका देशे राजनैतिकोहापोह मध्ये रानिल विक्रमसिंघे प्रधानमंत्री पदाय शपथं गृहीतवान्। राष्ट्रपतिः गोतबाया राजपक्षे इत्यनेन पदगोपनीयतायै विक्रमसिंघे प्रतिज्ञापितः। सोमवासरे विरोध प्रदर्शनस्य हिंसायाः च अनन्तरं महिंदा राजपक्षे प्रधानमंत्री पदम् अत्यजत्। ध्यानास्पदमस्ति यत् यूनाइटेड नेशनल पार्टी इति दलस्य नेता विक्रमसिंघे षष्ठवारं प्रधानमंत्री पदाय चितः। भारत ओमान संयुक्त व्यापार परिषदः दशमस्य उपवेशनस्य अवसरे ओमानस्य वाणिज्योद्योग निवेश संवर्धन मंत्री कैस बिन मुहम्मद अल यूसेफः उक्तवान् यत् अस्माकं सम्बन्धः 500 वर्ष पुरातनमस्ति। तेनोक्तं यत् द्वयोः देशयोः व्यापार संवर्धनाय इदम् उपवेशनं महत्वपूर्णं भविष्यति। ओमानस्य मन्त्री आशां प्रकटितवान् यत् भाविकाले भारतस्य औषधीय समवायानां भूमिका ओमाने वर्धिष्यति। आईपीएल इति क्रिकेट स्पर्धा मालिकायाम् अद्य मुम्बय्याः ब्रेबोर्न क्रीडाङ्गणे रॉयल चैलेंजर्स बेंगलोर दलं पंजाब किंग्स दलं सम्मुखीकरिष्यति। उभाभ्यामपि दलाभ्याम् अद्यतनम् एतत् द्वन्द्वम् अतितरां महत्वपूर्णमस्ति। ह्यः मुम्बय्याः वानखेड़े क्रीडाङ्गणे आईपीएल इति 20-प्रतिविंशति क्रिकेट प्रतिस्पर्धायां मुम्बई इंडियंस इत्येतत् दलं चेन्नई सुपर किंग्स इत्येतत् दलं 5 क्रीडकैः पराजयत्। मुम्बई दलस्य तिलक वर्मा सर्वाधिकारी 34 धावनाङ्कानि समधिगतानि। सूचना प्रसारण मंत्रालयेन कौन चलचित्र समारोहे प्रदर्श्यमानानां चलचित्राणां सूची प्रकाशिता। सूच्यां रॉकेटरी द नाम्बी इफेक्ट चलचित्रस्य वैश्विकं प्राक् प्रदर्शनं भविष्यति। एतस्मिन् चलचित्रे आर माधवन मुख्यां भूमिकां निर्वहत्। एतस्य प्रदर्शनं पलाइसे गोदावरी अल्फा बीटा गामा बूम्बा राइड धुई इत्येतेषां च चलचित्राणां प्रदर्शनं ओलंपिया थिएटर इत्यत्र। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।